नित्यम् जातवेदसम् देवम् वहन्ति केतवाः। दृशे विश्वाय सूर्यम् अपत्येतायवो यथा नक्षत्रायन्त्यक्तुभिः। सूराय विश्वचक्षसे अदृश्रमस्य केतवो विरश्मयो जनान् अनु भ्राजन्तो अग्नयो यथा। तरणिर्विश्वदर्शतो ज्योतिष्कृदसि सूर्य विश्वमाभासि रोचनम्। प्रत्यङ् देवानाम् विशः प्रत्यङ्गुदेषि मानुषान् प्रत्यङ् विश्वम् स्वर्दृशे। येना पावकचक्षसा भुरण्यन्तम् जनान् अनु त्वम् वरुण पश्यसि। विद्यामे शिरजस्।